जगत्पतिं निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं ध्यात्वा देवं महात्मानं विश्वं वन्द्यं प्रभुं गुरुम् किरीटकुण्डलाभ्यां च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रं इन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तुते अनन्तकमलाकान्त औदुम्बरस्थित प्रभो निरञ्जन महायोगिन् दत्तात्रेय नमोऽस्तुते महाबाहो मुनिमणे सर्वविद्या विशारदा स्थावरं जङ्गमात्मानं दत्तात्रेय नमोऽस्तुते ऐन्द्रियां पातु महावीर्यो वाग्ञां प्रणवपूर्वकम् यां यां दत्तात्रिजो रक्षे निर्वृत्यां भक्तवत्सलः प्रतीच्या पातु योगीशो योगिनां हृदये स्थितः अनिल्यां वरदः शम्भुः कौबार्यं जगतः प्रभुः अनिल्यां वरदः शम्भुः कौबेर्यां जगतः प्रभुः ऐशान्यां पातु मे रामो ऊर्ध्वं पातु महामुनिः षडक्षरो महामन्त्रः पात्वदस्ता जगत्पिता ऐश्वर्यपङ्क्तिदो रक्षे यदुराजवरप्रदः अकारादिचकारान्तः सदा रक्षेत् विभुस्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेद्भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठेत् नित्यं हृदयं सर्वकामदं पिशाच शाकिनी भूता डाकिनी काकिनी तथा ब्रह्म राक्षस वेताल कोटिंगा बालभूतकः गच्छन्ति पतनादेव नात्र कार्या विचारणा ब्रह्म राक्षस वेताल कोटिंगा बालभूतकः गच्छन्ति पतनादेव नात्र कार्या विचारणा।